महामृत्युञ्जय स्तोत्रम श्लोक 6 त्र्यक्षं चतुर्भुजं शान्तं जटा मकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटा मकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति।